वैद्य सुश्रुत दिनपाडगड अष्टांगहृदय संहितेतील सूत्रस्थानातील 26वा अध्याय शस्त्रविधी अध्याय आपण आता ऐकूया. अष्टांगहृदये सूत्रस्थानं षड्विंशोऽध्यायः. अथात शस्त्रविधिमध्यायं व्याख्यास्यामः इति हस्माहुरात्रेयादयो महर्षयः. षड्विंशतिः सुकर्मारैर्घटितानि यथाविधि शस्त्राणि रोमवाहीनि बाहुल्येनाङ्गुलानि षट्. सुरूपाणि सुधाराणि सुग्रहाणि च कारयेत्. अकरालानि सुद्मात सुतीक्ष्णावर्तितेयसि समाहितमुखाग्राणि नीलाम्भोजच्छवीनि च नामानुगतरूपाणि सदा सन्निहितानि च स्वोन्मानार्धचतुर्थांश फलान्येकैकशोऽपि च प्रायोद्वित्राणि युञ्जीत तानि स्थानविशेषतः. मण्डलाग्रं वृत्तिपत्रमुत्पलाद्यर्धधारके सर्पैषण्यं वेतसाख्यं शरार्यास्य त्रिकूर्चके कुशास्यं साटवदनमन्तर्वक्त्रार्धचन्द्रके व्रीहिमुखं कुठारी च शलाकाङ्गुलिशस्त्रके बलिशङ्करपत्राख्यं कर्तरी नखशस्त्रकम् दन्तलेखनकं सूच्यः कूर्चो नाम खजाह्वयम् आरा चतुर्विधाकारा तथा स्यात् कर्णवेधनी. मण्डलाग्रं फले तेषान्तर्जन्यन्तर्नखाकृति लेखने छेदने योज्यं बोधकी शुण्डिकादिषु वृद्धिपत्रं क्षुराकारैः छेदभेदनपाटने रुज्वग्रमुन्नते शोभे गम्भीरे च तदन्यथा नताग्रं पृष्ठतो दीर्घह्रस्ववक्त्रं यथाश्रयम् उत्पलाद्यर्धधाराख्ये भेदने छेदने तथा सर्पास्यङ्घ्राणकर्णार्षच्छेदनेऽर्धाङ्गुलं फले गतेरन्वेषणे श्लक्ष्णा गण्डूपदमुखैषणी भेदनार्थे परासूची मुखामूलनिविष्टखा वेतसंयधने श्राव्ये शरार्यास्य त्रिकूर्चके कुशाटावदने श्राव्ये द्व्यङ्गुलं स्यात्तयोः फलम् तद्वदन्तर्मुखन्तस्य फलमद्यर्धमङ्गुलम् अर्धचन्द्राननै चैतत्तथाद्यर्धाङ्गुलं फले व्रीहिवक्त्रं प्रयोज्यै च तच्छिरोदरयोर्व्यधे पृथुः कुठारी गोदन्त सदृशार्धाङ्गुलानना तयोर्ध्वदण्डया विध्येदुपर्यस्नां स्थितां शिराम् ताम्रीशलाकाद्विमुखी मुखे कुरुबकाकृतिः लिङ्गनाशन्तया विध्येत् कुर्यादङ्गुलिशस्त्रकम् मुद्रिका निर्गतमुखं फलेत्वर्धाङ्गुलायतम् योगतो वृद्धिपत्रेण मण्डलाग्रेण वा समम्
तत्प्रदेशिन्यग्रपर्व प्रमाणार्पणमुद्रिकम् सूत्रबद्धङ्गलस्रोतो रोगच्छेदनभेदने ग्रहणे शुण्डिकार्मादेर्बडिशं सुनताननम् छेदे स्नाङ्करपत्रन्तु खरधारं दशाङ्गुलम् विस्तारे द्व्यङ्गुलं सूक्ष्मदन्तं सुत्सरुबन्धनम् स्नायुसूत्रकचच्छेदे कर्तरी निभा वक्रर्जुधारन्त्विमुखं नखशस्त्रं नवाङ्गुलम् सूक्ष्मशल्योद्धृतिच्छेद भेदप्रच्छानलेखने एकधारै चतुष्कोणं प्रबद्धाकृतिचैकतः दन्तलेखनकन्तेन शोधयेत् दन्तशर्कराम् वृत्तागूढदृढः पाशे तिस्रः सूच्योऽत्र सीवने मांसलानां प्रदेशानां त्र्यस्रास्त्र्यङ्गुलमायता अल्पमांसास्ति सन्धिस्थ व्रणानां व्यङ्गुलायता व्रीहिवक्त्रा धनुर्वक्त्रा पक्वामाशयमर्मसु सा सार्धद्व्यङ्गुला सर्ववृत्तास्ताश्चतुरङ्गुलाः ऊर्जो वृत्तैकपीठस्थः सप्ताष्टौ वासुबन्धनाः सयोज्यो नीलिकाभ्यङ्ग केशशातेषु कुट्टने अर्धाङ्गुलमुखैर्वृत्तैरष्टाभिः कण्टकैः खजः पाणिभ्यां मध्यमानेन घ्राणात्तेन हरेदसृक् व्यधनं कर्णपालीनां यूथिकामुकुलाननम् आरार्धाङ्गुलवृत्तास्या तत्प्रवेशात् तथोर्ध्वतः चतुरस्रात्तया विद्येच्छोफं पक्वाम संशये कर्णपाली च बहलां बहलायाश्च शस्यते सूची त्रिभाग सुषिरा त्र्यङ्गुला कर्णवेधनी जलौकः क्षारदहन काचोपलनखादयः अलौहान्यनुशस्त्राणि तान्येवं च विकल्पयेत् अपराण्यपि यन्त्रादीन्युपयोगं च यौगिकम् उत्पाट्यपाट्यसीव्ययुष्य लेख्य प्रच्छानकुट्टनम् छेद्यं भेद्यं यथो मन्थो ग्रहो दाहश्च तत्क्रियाः कुण्ठखण्डतनुस्थूल ह्रस्वदीर्घत्ववक्रताः शस्त्राणां दोषः प्रकीर्तिताः छेदभेदनलेख्यार्थं शस्त्रं वृन्तफलान्तरे
तर्जनी मध्यमाङ्गुष्ठैर्गृह्णीयात् सुसमाहितः विस्रावणानिवृन्ताग्रे तर्जन्यङ्गुष्ठकेन च तलप्रच्छन्नवृन्ताग्रं ग्राह्यं व्रीहिमुखं मुखे मूलेष्वाहरणार्थानि क्रियासौकर्यतो परम् स्यान्नवाङ्गुलविस्तारः सुघनो द्वादशाङ्गुलः क्षौमपत्रोर्णकौशेयदुकूलमृदुचर्मजः विन्यस्तपाशः सुस्यूतः सान्तरोर्णास्थशस्त्रकः शलाकापिहितास्यश्च शस्त्रकोशः सुसञ्चयः जलौकसस्तु सुखिनां रक्तस्रावाय योजयेत् दोष्टाम्बुमत्स्यभेका हि शवकोऽथमलोद्भवाः रक्तः श्वेताभृशङ्कृष्णाश्चपलाः स्थूलपिच्छिलाः इन्द्रायुधविचित्रोर्ध्वराजयो रोमशाश्च सविषा वर्जयेत्ताभिः कण्डूपाकज्वरभ्रमाः विषपित्तास्रनुत्कार्यं तत्र शुद्धाम्बुजः पुनः निर्विषः शैवलश्यावावृत्ता नीलोर्ध्वराजयः कषायपृष्ठास्तन्वङ्ग्यः किञ्चित् पीतोदराश्च याः ता अप्यसम्यग्वमनात् प्रततञ् च निपातनात् सीदन्तीः सलिलं प्राप्य रक्तमत्ता इति त्यजेत् अथेतरा निशाकल्कयुक्तेऽम्भसि परिप्लुताः अवन्ति सोमे तक्रे वा पुनश्चाश्वासिता जले लागयेद्घृतमृत्स्तन्यरक्तशस्त्रनिपातनैः पिबन्तीरुन्नतस्कन्धाश्छादयेन्मृदुवाससा सम्पृक्ताद्दुष्टशुद्धास्राज्जलौकादुष्टशोणितम् आदत्ते प्रथमं हंसः क्षीरं क्षीरोदकादिव गुल्मार्शो विद्रधीन् कुष्ठवातरक्तगलामयान् नेत्रऋग्विषवीसर्पान् शमयन्ति जलौकसः दंशस्य तोदे कण्डवां वा मोक्षयेत् वामयेच्च ताम् पटुतैलाक्तवदनां श्नक्ष्णकण्डनरूषिताम् रक्षन् रक्तमदाद्भूयः सप्ताहन्तानपातयेत् पूर्ववत्पटुतादार्ढ्यं सम्यग्वान्ते जलौकसाम् क्लमोति योगान् मृत्युर्वा दुर्वान्ते स्तब्धता मदः अन्यत्रान्यत्र तः स्थाप्या घटे मृत्स्नाम्बुगर्भिणि लालादिकोऽथनाशार्थं सविषः स्युस्तदन्वयात् अशुद्ध
शतधौ श्रावयेद्दंशान् हरिद्रागुडमाक्षिकैः शतधौ ताज्यपि च वस्ततो लेपाश्च शीतलाः दुष्टरक्तापगमनात् सद्यो रागरुचां शमः अशुद्धैः चलितं स्थानात् स्थितं रक्तं व्रणाशये व्यम्ली भवेत् पर्युषितं तस्मात् तत्स्रावयेत् पुनः यौजान्नालाबुघटिका रक्तं पित्तेन दूषिते तासामललसंयोगात् यौजात्तु कफवायुना कफेन दुष्टं रुधिरन्न शृङ्गेण विनिर्हरेत् स्कन्नत्वात् वातपित्ताभ्यां दुष्टं शृङ्गेण निर्हरेत् गात्रं बध्वोपरि दृढं रज्ज्वापट्टेन वा समम् स्नायुसन्ध्यस्तिमर्माणि त्यजन् प्रच्छानमाचरेत् अधोदेशप्रविसृतैः पदैरुपरिगामिभिः न गाढघनतिर्यग्भिर्न पदे पदमाचरन् प्रच्छानेनैकदेशस्थं ग्रथितैः जलजन्मभिः हरेच्छृङ्गादिभिः सुप्तमसृग्व्यापि शिराव्यधैः प्रच्छानं पिण्डिते वा स्यातव गाढे जलौकसः त्वक्स्थे लाबुघटी शृङ्गं शिरैव व्यापके सृजि वातादिधाम वा शृङ्ग जलौको लाबुभिः क्रमात् श्रुतासृजः प्रदेहाद्यः शीतः स्याद्वायुकोपतः सदोदकण्डूः शोभस्थं सर्पिषोष्णेन सेचयेत् इति सूत्रस्थाने षड्विंशोऽध्यायः।